शिवस्तवराजस्तोत्रम्। ॐ नमः शिवाय। बाणासुरोवाच वन्दे सुराणां सारं च सुरेशं नीललोहितं योगीश्वरं योगबीजं योगिनां च गुरोर्गुरुं ज्ञानानन्दं ज्ञानरूपं ज्ञानबीजं सनातनं तपसां फलदातारं दातारं सर्वसम्पदां तपोरूपं तपोबीजं तपोधनधनं वरं वरं वरेण्यं वरदमीड्यं सिद्धगणैर्वरैः कारणं भुक्तिमुक्तीनां नरकारणवतारणम् आशुतोषं प्रसन्नास्यं करुणामयसागरं हिमचन्दनकुन्देन्दु कुमुदाम्भोजसन्निभं ब्रह्मज्योतिः स्वरूपं च भक्तानुग्रहविग्रहं विषयाणां विभेदेन बिभ्रतं बहुरूपकं जलरूपमग्निरूपमाकाशरूपमीश्वरं वायुरूपं चन्द्ररूपं सूर्यरूपं महत्प्रभुं आत्मनः स्वपदं दातुं समर्थं वलीलया भक्तजीवनमीशं च भक्तानुग्रहकातरं वेदानसक्तायं स्तोतुं किमहं स्तौतितं प्रभुं अपरिच्छिन्नमीशान महो वाङ्मनसोः परं व्याघ्रचर्माम्बरधरं वृषभस्थं दिगम्बरं त्रिशूलपट्टिशधरं सस्मितं चन्द्रशेखरम् इत्युक्तास्तवराजेन नित्यं बाणः सुसंयतः प्राणमच्छङ्करं भक्त्या दुर्वासाश्च मुनीश्वरः इदं स्तोत्रं महापुण्यं पठेद् भक्त्या च यो नरः स्नानस्य सर्वतीर्थानां फलमाप्नोति निश्चितम् अपुत्रो लभते पुत्रं वर्षमेकं शृणोति यः संयतश्च हविष्यासि प्रणम्य शङ्करं गुरुं गलत्कुष्ठी महाशूली वर्षमेकं शृणोति यः अवश्यं मुच्यते रोगात् व्यासवाक्यमिति श्रुतं कारागारेऽपि बद्धो यो नैव प्राप्नोति निर्वृतिं स्तोत्रं श्रुत्वा मासमेकं मुच्यते बन्धनाद्ध्रुवम् भ्रष्टराज्यो लभेद्राज्यं भक्त्या मासं शृणोति यः मासं श्रुत्वा संयतश्च लभेद् भ्रष्टधनो धनं यक्ष्मग्रस्तो वर्षमेकमास्तिको यः शृणोतु चेत् निश्चितं मुच्यते रोगात् शङ्करस्य प्रसादतः यः शृणोति सदा भक्त्या स्तवराजमिमं द्विज तस्यासाध्यं त्रिभुवने नास्ति किञ्चिच्च शौनक कदाचित् बन्धुविच्छेदो न भवेत् तस्य भारते अचलं परमेश्वर्यं लभते नात्र संशयः सुसंयतोति भक्त्या च मासमेकं शृणोति यः अभार्यो लभते भार्यां सुविनीतां सतीवरां
महामूर्खश्च दुर्मेधा माशमेकं शृणोति यः बुद्धिं विद्यां च लभते गुरुपदेशमात्रतः कर्म दुःखी दरिद्रश्च मासं भक्त्या शृणोति यः ध्रुवं वित्तं भवेत् तस्य शङ्करस्य प्रसादतः इहलोके सुखं भुक्त्वा कृत्वा कीर्तिं सुदुर्लभं नानाप्रकारधर्मं च यात्यन्ते शङ्करालयं पार्षदप्रवरो भूत्वा सेवते तत्र शङ्करं यः शृणोति त्रिसन्ध्यं च नित्यं स्तोत्रमनुत्तमम् शिवस्तवराजस्तोत्रम्। ॐ नमः शिवाय। बाणासुर उवाच वन्दे सुराणां सारं च सुरेशं नीललोहितं योगीश्वरं योगबीजं योगिनां च गुरोर्गुरुं ज्ञानानन्दं ज्ञानरूपं ज्ञानबीजं सनातनं तपसां फलदातारं दातारं सर्वसम्पदां तपोरूपं तपोबीजं तपोधनधनं वरं वरं वरेण्यं वरदमीड्यं सिद्धगणैर्वरैः कारणं भुक्तिमुक्तीनां नरकारणवतारणम् आशुतोषं प्रसन्नास्यं करुणामयसागरं हिमचन्दनकुन्देन्दु कुमुदाम्भोजसन्निभं ब्रह्मज्योतिः स्वरूपं च भक्तानुग्रहविग्रहं विषयाणां विभेदेन बिभ्रतं बहुरूपकं जलरूपमग्निरूपमाकाशरूपमीश्वरं वायुरूपं चन्द्ररूपं सूर्यरूपं महत्प्रभुम् आत्मनः स्वपदं दातुं समर्थं वलीलया भक्तजीवनमीशं च भक्तानुग्रहकातरं वेदानसक्तायं स्तोतुं किमहं स्तौति तं प्रभुम् अपरिच्छिन्नमीशान महो वाङ्मनसोः परं व्याघ्रचर्माम्बरधरं वृषभस्थं दिगम्बरं त्रिशूलपट्टिशधरं सस्मितं चन्द्रशेखरम् इत्युक्तास्तव राजेन नित्यं बाणः सुसंयतः प्राणमच्छङ्करं भक्त्या दुर्वासाश्च मुनीश्वरः इदं स्तोत्रं महापुण्यं पठेद् भक्त्या च यो नरः स्नानस्य सर्वतीर्थानां फलमाप्नोति निश्चितम् अपुत्रो लभते पुत्रं वर्षमेकं शृणोति यः संयतश्च हविष्यासि प्रणम्य शङ्करं गुरुं गलत्कुष्ठी महाशूली वर्षमेकं शृणोति यः अवश्यं मुच्यते रोगात् व्यासवाक्यमिति श्रुतं कारागारेऽपि बद्धो यो नैव प्राप्नोति निर्वृतिं स्तोत्रं श्रुत्वा मासमेकं मुच्यते बन्धनाद्ध्रुवम् भ्रष्टराज्यो लभेद्राज्यं भक्त्या मासं शृणोति यः मासं श्रुत्वा संयतश्च लभेद् भ्रष्टधनो धनम्
यक्ष्मग्रस्तो वर्षमेकमास्तिको यः शृणोतु चेत् निश्चितं मुच्यते रोगात् शङ्करस्य प्रसादतः। यः शृणोति सदा भक्त्या स्तवराजमिमं द्विज तस्यासाध्यं त्रिभुवने नास्ति किञ्चित् शौनक। कदाचित् बन्धुविच्छेदो न भवेत् तस्य भारते अचलं परमेश्वर्यं लभते नात्र संशयः। सुसंयतोति भक्त्या च मासमेकं शृणोति यः अभार्यो लभते भार्यां सुविनीतां सतीवरां। महामूर्खश्च दुर्मेधा मासमेकं शृणोति यः बुद्धिं विद्यां च लभते गुरुपदेशमात्रतः। कर्मदुःखी दरिद्रश्च मासं भक्त्या शृणोति यः ध्रुवं वित्तं भवेत् तस्य शङ्करस्य प्रसादतः। इहलोके सुखं भुक्त्वा कृत्वा कीर्तिं सुदुर्लभां नानाप्रकारधर्मं च यात्यन्ते शङ्करालयम्। पार्षदप्रवरो भूत्वा सेवते तत्र शङ्करं यः शृणोति त्रिसन्ध्यं च नित्यं स्तोत्रमनुत्तमम्। शिवस्तवराजस्तोत्रम्। ॐ नमः शिवाय। बाणासुर उवाच वन्दे सुराणां सारं च सुरेशं नीललोहितं योगीश्वरं योगबीजं योगिनां च गुरोर्गुरुं ज्ञानानन्दं ज्ञानरूपं ज्ञानबीजं सनातनं तपसां फलदातारं दातारं सर्वसम्पदां तपोरूपं तपोबीजं तपोधनधनं वरं वरं वरेण्यं वरदमीड्यं सिद्धगणैर्वरैः कारणं भुक्तिमुक्तीनां नरकारणवतारणम् आशुतोषं प्रसन्नास्यं करुणामयसागरं हिमचन्दनकुन्देन्दु कुमुदाम्भोजसन्निभं ब्रह्मज्योतिः स्वरूपं च भक्तानुग्रहविग्रहं विषयाणां विभेदेन बिभ्रतं बहुरूपकं जलरूपमग्निरूपमाकाशरूपमीश्वरं वायुरूपं चन्द्ररूपं सूर्यरूपं महत्प्रभुम् आत्मनः स्वपदं दातुं समर्थं वलीलया भक्तजीवनमीशं च भक्तानुग्रहकातरं वेदानसक्तायं स्तोतुं किमहं स्तौति तं प्रभुम् अपरिच्छिन्नमीशान महो वाङ्मनसोः परं व्याघ्रचर्माम्बरधरं वृषभस्थं दिगम्बरं त्रिशूलपट्टिशधरं सस्मितं चन्द्रशेखरम् इत्युक्तास्तवराजेन नित्यं बाणः सुसंयतः प्राणमच्छङ्करं भक्त्या दुर्वासाश्च मुनीश्वरः इदं स्तोत्रं महापुण्यं पठेद् भक्त्या च यो नरः स्नानस्य सर्वतीर्थानां फलमाप्नोति निश्चितम् अपुत्रो लभते पुत्रं वर्षमेकं शृणोति यः
संयतश्च हविष्यासि प्रणम्य शङ्करं गुरुं। गलत्कुष्ठी महाशूली वर्षमेकं शृणोति यः अवश्यं मुच्यते रोगात् व्यासवाक्यमिति श्रुतं। कारागारेऽपि बद्धो यो नैव प्राप्नोति निर्वृतिं स्तोत्रं श्रुत्वा मासमेकं मुच्यते बन्धनात् ध्रुवम्। भ्रष्टराज्यो लभेद्राज्यं भक्त्या मासं शृणोति यः मासं श्रुत्वा संयतश्च लभेद् भ्रष्टधनो धनम्। यक्ष्मग्रस्तो वर्षमेकमास्तिको यः शृणोतु चेत् निश्चितं मुच्यते रोगात् शङ्करस्य प्रसादतः। यः शृणोति सदा भक्त्या स्तवराजमिमं द्विज तस्यासाध्यं त्रिभुवने नास्ति किञ्चित् शौनक। कदाचित् बन्धुविच्छेदो न भवेत् तस्य भारते अचलं परमेश्वर्यं लभते नात्र संशयः। सुसंयतोति भक्त्या च मासमेकं शृणोति यः अभार्यो लभते भार्यां सुविनीतां सतीवरां। महामूर्खश्च दुर्मेधा मासमेकं शृणोति यः बुद्धिं विद्यां च लभते गुरुपदेशमात्रतः। कर्मदुःखी दरिद्रश्च मासं भक्त्या शृणोति यः ध्रुवं वित्तं भवेत् तस्य शङ्करस्य प्रसादतः। इहलोके सुखं भुक्त्वा कृत्वा कीर्तिं सुदुर्लभं नानाप्रकारधर्मं च यात्यन्ते शङ्करालयम्। पार्षदप्रवरो भूत्वा सेवते तत्र शङ्करं यः शृणोति त्रिसन्ध्यं च नित्यं स्तोत्रमनुत्तमम्। शिवस्तवराजस्तोत्रम्। ॐ नमः शिवाय। बाणासुरोवाच वन्दे सुराणां सारं च सुरेशं नीललोहितं योगीश्वरं योगबीजं योगिनां च गुरोर्गुरुं। ज्ञानानन्दं ज्ञानरूपं ज्ञानबीजं सनातनं तपसां फलदातारं दातारं सर्वसम्पदां। तपोरूपं तपोबीजं तपोधनधनं वरं वरं वरेण्यं वरदमीड्यं सिद्धगणैर्वरैः। कारणं भुक्तिमुक्तीनां नरकारणवतारणम्। आशुतोषं प्रसन्नास्यं करुणामयसागरं हिमचन्दनकुन्देन्दु कुमुदाम्भोजसन्निभं। ब्रह्मज्योतिः स्वरूपं च भक्तानुग्रहविग्रहं विषयाणां विभेदेन बिभ्रतं बहुरूपकं। जलरूपमग्निरूपमाकाशरूपमीश्वरं वायुरूपं चन्द्ररूपं सूर्यरूपं महत्प्रभुम्। आत्मनः स्वपदं दातुं समर्थं वलीलया भक्तजीवनमीशं च भक्तानुग्रहकातरं। वेदानसक्तायं स्तोतुं किमहं स्तौति तं प्रभुम्। अपरिच्छिन्नमीशान
महो वाङ्मनसोः परं व्याघ्रचर्माम्बरधरं वृषभस्थं दिगम्बरं त्रिशूलपट्टिशधरं सस्मितं चन्द्रशेखरम् इत्युक्तास्तव राजेन नित्यं बाणः सुसंयतः प्राणमच्छङ्करं भक्त्या दुर्वासाश्च मुनीश्वरः। इदं स्तोत्रं महापुण्यं पठेद् भक्त्या च यो नरः स्नानस्य सर्वतीर्थानां फलमाप्नोति निश्चितम्। अपुत्रो लभते पुत्रं वर्षमेकं शृणोति यः संयतश्च हविष्यासि प्रणम्य शङ्करं गुरुं। गलत्कुष्ठी महाशूली वर्षमेकं शृणोति यः अवश्यं मुच्यते रोगात् व्यासवाक्यमिति श्रुतम्। कारागारेऽपि बद्धो यो नैव प्राप्नोति निर्वृतिं स्तोत्रं श्रुत्वा मासमेकं मुच्यते बन्धनाद्ध्रुवम्। भ्रष्टराज्यो लभेद्राज्यं भक्त्या मासं शृणोति यः मासं श्रुत्वा संयतश्च लभेद् भ्रष्टधनो धनम्। यक्ष्मग्रस्तो वर्षमेकमास्तिको यः शृणोतु चेत् निश्चितं मुच्यते रोगात् शङ्करस्य प्रसादतः। यः शृणोति सदा भक्त्या स्तवराजमिमं द्विज तस्यासाध्यं त्रिभुवने नास्ति किञ्चित् शौनक। कदाचित् बन्धुविच्छेदो न भवेत् तस्य भारते अचलं परमैश्वर्यं लभते नात्र संशयः। सुसंयतोति भक्त्या च मासमेकं शृणोति यः अभार्यो लभते भार्यां सुविनीतां सतीवरां। महामूर्खश्च दुर्मेधा मासमेकं शृणोति यः बुद्धिं विद्यां च लभते गुरुपदेशमात्रतः। कर्मदुःखी दरिद्रश्च मासं भक्त्या शृणोति यः ध्रुवं वित्तं भवेत् तस्य शङ्करस्य प्रसादतः। इहलोके सुखं भुक्त्वा कृत्वा कीर्तिं सुदुर्लभं नानाप्रकारधर्मं च यात्यन्ते शङ्करालयम्। पार्षदप्रवरो भूत्वा सेवते तत्र शङ्करं यः शृणोति त्रिसन्ध्यं च नित्यं स्तोत्रमनुत्तमम्।